अथ पंचमोऽध्यायः। श्रीशुक उवाच तस्यां स पाञ्चजन्यां वै विष्णुमायोपबृंहितः हर्यश्वसंज्ञानयुतं पुत्रा न जनयद्विभुः अपृथक् धर्मशीलास्ते सर्वे दाक्षायणा नृप पित्रा प्रोक्तः प्रजासर्गे प्रतीचिं तत्र नारायणसरस्तीर्थं सिन्धुसमुद्रयोः संगमो यत्र सुमहन्मुनिसिद्धनिषेवितं तदुपस्पर्शनादेव विनिर्धूतमलाशयाः धर्मे पारमहंस्ये च प्रोत्पन्नमतयोऽप्युत तेऽपि रेतप एवोग्रं पित्रा देशेन यन्त्रिताः प्रजाविवृद्धये यत्तान् देवर्षिस्तान् ददर्शः उवाच चाथ हर्यश्वः कथं स्रक्ष्यथ वै प्रजाः अदृष्ट्वान्तं भुवो यूयं बालिशाबतपालकाः तथैकपुरुषं राष्ट्रं बिलं चादृष्टनिर्गमं बहुरूपां स्त्रियं चापि पुमान् सम्पुंश्चलीपतिं नदीमुभयतो वाहां पञ्चाद्भुतं गृहं क्वचिद्धंसं चित्रकथं क्षौरपव्यं स्वयं भ्रमिं कथं स्वपितुरादेशमविद्वांसो विपश्चितः अनुरूपमविज्ञाय अहो सर्गं करिष्यथ। श्रीशुक उवाच तन्निशम्याथ हर्यश्वा औत्पत्तिकमनीषया वाचः कूटं तु देवर्षेः स्वयं विममृषुर्धिया भूक्षेत्रं जीवसंज्ञं यद् अनादिनिजबन्धनम् अदृष्ट्वा तस्य निर्वाणं किमसत्कर्मभिर्भवेत् एक एवेश्वरस्तुर्यो भगवान् स्वाश्रयः परः तमदृष्ट्वा भवं पुंसः किमसत्कर्मभिर्भवेत् पुमान्नैवैति यद्गत्वा बिलस्वर्गं गतो यथा प्रत्यग्धामा विद इह किमसत्कर्मभिर्भवेत् नानारूपात्मनो बुद्धिः स्वैरिणीव गुणान्विता तन्निष्ठामगतस्येह किमसत्कर्मभिर्भवेत् तत्सङ्गभ्रंशितैश्वर्यं संसरन्तं कुभार्यवत् तद्गतिरबुधस्येह किमसत्कर्मभिर्भवेत् सृष्ट्यप्ययकरीं मायां वेलाकुलान्तवेगितां मत्तस्य तामविघ्नस्य किमसत्कर्मभिर्भवेत् पञ्चविंशतितत्त्वानां पुरुषोद्भूतदर्पणम् अध्यात्ममबुधस्येह किमसत्कर्मभिर्भवेत् ऐश्वरं शास्त्रमुत्सृज्य बन्धमोक्षानुदर्शनं विविक्तपदमग्नाय किमसत्कर्मभिर्भवेत् कालचक्रं भ्रमिस्तीक्ष्णं सर्वं निष्कर्षयज्जगत् स्वतन्त्रमबुधस्येह किमसत्कर्मभिर्भवेत् शास्त्रस्य पितुरादेशं यो न वेदनिवर्तकं कथं तदनुरूपाय गुणविश्रम्भ्युपक्रमेत् इति व्यवसिता राजन् हर्यश्वा एकचेतसः प्रययुस्तं परिक्रम्य पन्थानमनिवर्तनं स्वरब्रह्मणि निर्भात हृषीकेशपदाम्बुजे अखण्डं चित्तमावेश्य लोकाननुचरन् मुनिः नाशं निशम्य पुत्राणां नारदाच्छीलशालिनाम् अन्वतप्यत कशोचन् सुप्रजस्त्वं शुचां पदं स भूयः पाञ्चजन्यायामजेन परिसान्त्वितः पुत्रान् जनयद्दक्षः शबलाश्वान् सहस्रशः तेऽपि पित्रा समादिष्टाः प्रजासर्गे धृतव्रताः नारायणसरो जग्मुर्यत्र सिद्धाः स्वपूर्वजाः तदुपस्पर्शनादेव विनिर्धूतमलाशयाः जपन्तो ब्रह्म परमं ते पुस्तेऽत्र महत्तपः अभक्षाः कतिचिन्मासान् कतिचिद्वायुभोजनाः आराधयन् मन्त्रमिमम् अभ्यस्यन्त इडस्पतिम् ॐ नमो नारायणाय पुरुषाय महात्मने विशुद्धसत्त्वधिष्ण्याय महाहंसाय धीमहि इति तानपि राजेन्द्र प्रतिसर्गधियो मुनिः उपेत्य नारदः प्राह वाचः कूटानि पूर्ववत् दाक्षायणः संशृणुत गदतो निगमं मम अन्विच्छतानुपदवीं भ्रातॄणां भ्रातृवत्सलाः भ्रातॄणां प्रायणं भ्राता यो नु तिष्ठति धर्मवित् स पुण्यबन्धुः पुरुषो मरुद्भिः सह मोदते एतावदुक्त्वा प्रययौ नारदो मोघदर्शनः तेऽपि चान्वगमन्मार्गं भ्रातॄणामेव मारिष सध्रीचीनं प्रतीचीनं परस्यानुपथं गताः नाद्यापि ते निवर्तन्ते पश्चिमायामिनीरिव एतस्मिन् काल उत्पातान् बहून् पश्यन् प्रजापतिः पूर्ववन्नारदकृतं पुत्रनाशमुपाशृणोत् चुक्रोधनारदायासौ पुत्रशोकविमूर्च्छितः देवर्षिम् उपलभ्याः रोषाद्विस्फुरिताधरः दक्ष उवाच
अहो असाधो साधूनां साधुलिङ्गेन नस्त्वया असाध्वकार्यर्भकाणां भिक्षोर्मार्गः प्रदर्शितः ऋणैस्त्रिभिर्मुक्तानाममीमांसितकर्मणां विघातश्रेयसः पापलोकयोरुभयोः कृतः एवं त्वं निरनुक्रोशो बालानां मतिभिद्धरेः पार्षदमध्ये चरसि यशोहानिरपत्रपः ननु भागवता नित्यं भूतानुग्रहकातराः ऋते त्वां सहृदघ्नं वै वैरङ्करमवैरिणां नेत्थं पुंसां विरागस्यात् त्वया केवलिना मृषा मन्यसे यद्युपशमं स्नेहपाशनिकृन्तनं नानुभूय न जानाति पुमान् विषयतीक्ष्णतां निर्विद्येत स्वयं तस्मान्न तथा भिन्नधिः परैः यन्नस्त्वं कर्मसन्धानां साधूनां गृहमेधिनां कृतवानसि दुर्मर्षं विप्रियं तव मर्षितं तन्तुकृन्तन यन्नस्त्वमभद्रमचरः पुनः तस्माल्लोकेषु ते मूढ न भवेद्भ्रमतः पदम्। श्रीशुक उवाच प्रतिजग्राह तद्बाढं नारदः साधुसम्मतः एतावान् साधुवादो हि तितिक्षेतेश्वरः स्वयम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारदशापो नाम 5मोऽध्यायः।